रिकॉर्ड जाएगा ना मस्त। हाँ, मुखम करोति वाचालम् अंगुम लंघयते गिरिं यत्कृपा तमहं वंदे परमानंद माधवम् अज्ञानतिमिरान्धस्य ज्ञानांजनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः। गत कक्षायां मया शौचस्मोक्षष्टाभ्यां विस्तृत सूत्रम् इति सूत्रस्य सुङस्योः उकारेकारौ ज स ट ङ पाश्चेतः इति तावत् परम मूले या पंक्ति समागता तस्या पंक्ते व्याख्यानं विहितम्। तत्र तावत् प्रक्रिया कौमुदीकारस्य मतं खंडितं श्रीमता भट्टोजिदीक्षितेन। तत्र यदि काचित् शंका भवतां समेषां भवेत् तर्हि इदानीम् आदौ शंकाया समाधानं भवेत् तदग्रे तथा तत्परं तावत् अग्रे गच्छामः। इदानीं प्रश्नः भवतां यदि केषाञ्चित् अस्ति तर्हि वदेत्। हा तत्र यः भवद्भिः स्वौचस्मोच्छष्टाभ्यामिति सूत्रं प्रतिपादितं तत्र एते स्वादेः प्रत्ययाः तत्र ज्ञाप्रातिपदिकन्ता दावन्तप्रातिपदिकाश्चपरे भवन्ति इति। एवञ्च तत्र प्रत्ययः परश्च इत्यपि वर्तते। एवञ्च ज्ञाप्रातिपदिका इत्यत्र प्रातिपदिका इत्यत्र पञ्चमीविभक्ति वर्तते। तत्र यत्र पञ्चमीविभक्ति तत्र तस्मात् इत्युत्तरस्य इति स्वतः उपतिष्ठते। पञ्चमी निर्देशेन क्रियमाणं नित्कार्यं तद्वर्णान्तरेणाभिवैतस्य परस्य गेयमिति। एवञ्च तत्र तस्मादित्युत्तरस्य इत्यनेनैव सिद्धे पुनः प्रत्ययः परस्य इत्यस्य परस्य इति सूत्रस्य कावश्यकता। यतोहि अयमपि प्रत्ययः साक्षादेव परः प्रत्ययः परश्च इति कथं यदि उच्यते तत्र धातोः क्रियते तर्हि तत्र तत्रापि तत्र धातोः इत्यत्रापि पञ्चमी विभक्तिः कृतः वर्तते तस्मात् धातोः परः तथा पञ्चमी तथा स्वतः तस्मात् इत्युत्तरस्य इति आगच्छति तथा स्वतः एव धातोः पर एव प्रत्ययाः भविष्यन्ति। एवञ्च तत्र प्रत्ययाः तत्र प्रातिपदिकादेव भवन्ति एवञ्च धातोः प्रत्ययाः भवन्ति। एवञ्च तत्र प्रातिपदिकाः भवन्ति तथा ज्ञाप्रातिपदिका इत्यत्र पञ्चमी धातोः प्रत्ययाः भवन्ति तत्र धातुः इत्येव अस्ति। किमर्थं प्रत्यय सूत्रस्य बुद्धम् अस्य प्रश्नः अवगतः सर्वैः सर्वैः प्रश्नः अवगतः पृष्ठे अस्ति सः बालः स एकवारं वदेत् अथवा बाकी सः अथवा कश्च पृष्ठे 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 माइक् यच्छ तुषारः अवगच्छति बाकी सः प्रश्नः अवगतः प्रश्नः अवगतः बाकी सः नहि श्रीवत्सः प्रश्नम् अवगतवान् वदतु एकवारम् एकवारं ध्यानं दातव्यं ज्ञाप्रातिपदिकात् इत्यत्र दिगर्थे कञ्चित् वर्तते तत्र उत्तरस्य इति इत्यर्थस्तु तस्मादित्युत्तरस्य इत्यनेनैव सिद्ध परस्य इति सूत्रः किमर्थं सूत्रं किमर्थं बुद्धम् इदानीम् अच्छा अहमेव ब्रवी उत्तरं कश्चन जानाति क्या बात उत्तरं दास्य अयम् एकवारं भवत् पक्षतः एव उत्तरं भवेत् आदौ तर्हि अहं तत्र महोदयेन पृष्टं यत् चतुर्थ अध्यायस्थ सूत्रम् अस्ति प्रथमसूत्रं चतुर्थ अध्यायस्य प्रथमपादस्य प्रथमसूत्रं विद्यते ज्ञाप्रातिपदिकात् तत्र ततः अग्रे ज्ञाप्रातिपदिकात् ज्ञाप्रातिपदिकात् इति अधिकृत्य सर्वेभ्यः सूत्रेभ्यः सम्बध्यते तर्हि स्वतः एव तत्र तस्मादित्युत्तरस्य इत्यनेन सूत्रेण तत्र अव्यविहित उत्तर इति अर्थः लभ्यते चेत् तत्र कापि समस्या नास्ति। पुनः अत्र परश्च इति सूत्रं किमर्थं भगवद्भिः पाणिनिभिः निबद्धम् इति कृत्वा तत्र सत्यं तत्र अव्यवहित उत्तर प्रत्ययाः भवन्ति इति अर्थं लभ्यते किन्तु तर्हि तर्हि तस्मात् इत्युत्तरस्य इत्यनेनैव सिद्धे तत्र परश्च इत्यत्र परश्च इति सूत्रं यः कृतं तत् नियमार्थं भवति।
तत् नियम नियमस्य रूपं किं यत् प्रत्ययः परो एव भवति अर्थात प्रत्ययः यत् यदा कदापि भवति तथा परो एव भवति तेन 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 एका परिभाषा अपि सिद्ध्यति यत् न केवला प्रकृतिः प्रयोक्तव्या नापि केवलाः प्रत्ययाः प्रयोक्तव्या अत एव कुत्रचित् केवलस्य प्रकृतेः प्रयोगः न भवति और कुत्रचित् केवलस्य प्रत्ययस्य प्रयोगोऽपि न भवति अस्तु अर्धं साधु उक्तं तथा च प्रत्ययः पर एव भवति एतादृशः यदि नियमः स्वीक्रियेत तर्हि एकः प्रयोगः अस्ति बहुपटु प्रत्ययः परः भवत्येव बहुपटु इत्यत्र दोषः स्यात् अत्र प्रत्ययः परः भवत्येव प्रत्ययः परे एव भवति तर्हि अत्र पूर्वः प्रत्ययः कथं तावत् प्रत्ययः पर एव भवति इति नियमः कर्तुं शक्यते अतः अतः सूत्रं दातुं शक्यते अस्तु अहमेव करोमि साधु समाहितं भवत् अनेन बालकेन साधु समाहितम् एवमस्ति यत्र कुत्रापि प्रत्ययस्य विधानं करोमि यत्र कुत्रापि भगवता पाणिनिना प्रत्ययस्य विधानं कृतमस्ति तत्र सर्वत्र तावत् कस्य निर्देशः अस्ति पञ्चमी व्यक्ते निर्देशः कृतो विद्यते पञ्चमी व्यक्ते निर्देशे कृते सति एकं सूत्रमस्ति तस्मादित्युत्तरस्य उत्तरः इति जो हि अंशः सः अंशः तावत् तत्र उपतिष्ठते तर्हि प्रत्ययाः उत्तरे स्वतः एव भविष्यन्ति परस्य सूत्रं किमर्थम् इति एतेषां प्रश्नः तावत् आसीत् तर्हि तावत् पूर्वपक्षी पुनः वदति यद्यपि अनेन समाधानं यद् दत्तं तत् समाधानं सम्यक् एव वर्तते नियमस्वरूपे किञ्चित् परिवर्तनं वयं कुर्मः तावत् अनेन सूत्रमिदम् एवमेवं परश्चित् सूत्रं व्यर्थं सिद्धे सति आरभ्यमानो विधि नियमाय कल्पते तर्हि इदं सूत्रं व्यर्थं सज्ञापयति प्रत्ययः पर एव भवति इति नियमः नष्टः भवति प्रत्ययः परः भवत्येव एतादृशः नियमः क्रियते तेन किम् आयाति तेन आयाति न केवला प्रकृतिः प्रयोक्तव्या नापि केवलः प्रत्ययः न केवला प्रकृतिः प्रयोक्तव्या नापि केवलः प्रत्ययः इति तावत् नियमः सिद्धो भवति तेन किम् आगच्छति अपरनिश्चितं न प्रयुञ्जीत अपदं न प्रयुञ्जीत परनिश्चितत्वं पारिभाषिकमस्ति एतत् सर्वं भवन्तः जानन्ति एव अतः परश्चित् सूत्रं नियमार्थमस्ति परश्चित् सूत्रं व्यर्थं सत् नियमयति बुद्धं ततः प्राक् ये पूर्वपक्षी पुनः वदति भवतां प्रश्नस्य प्रश्नं दृढं कर्तुं खलु ब्रवीमि तत्र तावत् पूर्वपक्षी पुनः वदति अयि भो सर्वत्र तावत् पञ्चम्यन्तम् उद्दिश्य एव प्रत्यया विहिताः सन्ति एवं नास्ति एकं सूत्रमस्ति गापोष्टक् किं सूत्रमस्ति गापोष्टक् टक् इति प्रत्ययः विहितः अस्ति गापोः इत्यत्र षष्ठी व्यक्तिः न तावत् पञ्चमी व्यक्तिः तर्हि अत्र तावत् प्रत्ययः परः कथं स्यात् तर्हि सर्वत्र पञ्चमीं विभक्तिम् उद्देश्य एव प्रत्ययः विहिताः सन्ति इति नास्ति अतः एतादृशे स्थले कदाचित् भवितुम् अर्हति इति पूर्वपक्षी वदति तदानीं सिद्धान्तपक्षः तेन उपस्थापितं यत् नियमार्थमेव सूत्रम् इदं विद्यते अयमस्ति सिद्धान्तपक्षः सिद्धान्तपक्षी पुनः वदति कि गापोः स्टक् इति सूत्रे षष्ठ्यर्थम् आनन्तर्यरूपं षष्ठ्यर्थः गृह्यते तत्र आनन्तर्यरूपः अर्थः गृह्यते अतः अनन्तरं तत्रापि तावत् परस्य सूत्रस्य आवश्यकता नास्ति गापा इति एतस्य अनन्तरः एव प्रत्ययः भविष्यति अतः आनन्तर्यरूपः अर्थः तत्र आनन्तर्यं षष्ठ्यर्थः अतः तावत् तत्रापि स्वतः एव अनन्तरे एव प्रत्ययो भविष्यति तदर्थमपि तावत्
परश्चित सूत्रं नास्ति अतः परश्चित सूत्रं व्यर्थी भूय ज्ञापयति प्रत्ययः परो भवत्येव तिर् न केवल आपत्ति प्रयोक्तव्या नापि केवल प्रत्ययः अपदं न प्रयुञ्जीत अपरनिश्चितं न प्रयुञ्जीत इति नियमः आगच्छति अतः एतेन साधु एव उक्तं केवलम् एतादृशः एव परिष्कारः कर्तव्यः प्रत्ययः परः भवत्येव भवन् इत्यस्य अनन्तरम् एव कारः योजनीयः अन्यथा प्रत्ययः पर एव भवति बहुपटु इत्यत्र दोषः स्यात् अतः प्रत्ययः परः भवत्येव न केवलापत्ति प्रयोक्तव्या नापि केवलापत्त्या अयमेव अस्ति अयमस्ति सिद्धान्तः बुद्धम् उत्तरमागतम् इदानीम् अग्रे चलामः हा तर्हि अग्रे पठतु इदानीम् अग्रे पाठः चलेत् मै यच्छ सौजस्मौ इत्यस्य अनन्तरं पाठ हा सुपः सुप इति सूत्रमस्ति सुप इति सूत्रस्य अर्थः एकं सूत्रमस्ति तिङः एक तिङ्सु एकवचन ति इति एकवचनं तस् इति द्विवचनं झि इति बहुवचनं सिप् इति एकवचनं हस् इति द्विवचनं थ इति बहुवचनम् अच्छा तिङः एकवचन द्विवचन बहुवचन संज्ञा केन सूत्रेण विधीयते तानेकवचन द्विवचन इति सूत्रेण तिङः एकवचन द्विवचन बहुवचन संज्ञा विधीयते तानेकवचन द्विवचन बहुवचनानेकसः बुद्धं सुपः एकवचन तिङस्तिङ्तिङि सूत्रात् तिङः इति पदम् अनुवर्तते कुत्र तान्येकवचन द्विवचन बहुवचनान्येकसः इति सूत्रे तिङस्तिङ्तिङि इत्यतः तिङः इति पदम् अनुवर्तते तेन तिङः एकवचन द्विवचन बहुवचन संज्ञा विधीयते तान्येकवचन द्विवचन बहुवचन इति सूत्रेण सुपः एकवचन द्विवचन बहुवचन संज्ञा सु इति एकवचनम् औ इति द्विवचनं जस् इति बहुवचनम् अम इति एकवचनम् औट् इति द्विवचनं षस् इति बहुवचनं सुप एकवचन द्विवचन बहुवचन संज्ञा केन सूत्रेण विधीयते सुप इति सूत्रेण तदर्थं सूत्रमागतं सुप अत्र तावत् सुप इति सूत्रे तान्येकवचन द्विवचन बहुवचन बहुवचनान्येकसः इति सम्पूर्णं सूत्रम् अनुवर्तते तर्हि सम्पूर्णं सूत्रम् अनुवर्तते अतः सुपः लब्ध प्रथमादया संज्ञा प्राचां संज्ञा लब्धा सन्ति तर्हि सुपः सुपः एकवचन द्विवचन बहुवचन माने प्रथमादि संज्ञा या विहिता अस्ति तासु अपि त्रिकं यद् अस्ति अर्थात् सु औ जस इति त्रिकम् अस्ति अम औ सस इति त्रिकम् अस्ति ताभ्यां व्यस् इति त्रिकम् अस्ति एतेषु एकसः माने प्रत्येकम् इत्यस्य अर्थात् एकैकस्य एकैकस्य अर्थात् सु इत्यस्य एकवचन वचनं संज्ञा प्रथमा इत्यत्र सु इत्यस्य प्रथम सु इत्यस्य एकवचन संज्ञा औ इत्यस्य द्विवचन संज्ञा तथा च जस इत्यस्य बहुवचन संज्ञा एवमेव द्वितीया विभक्तौ अपि अम इत्यस्य एकवचन संज्ञा तथा च औट् इत्यस्य द्विवचन संज्ञा तथा च सस् इत्यस्य बहुवचनसंज्ञा क्रमेण सुप इति सूत्रेण तान्येकवचन बहुवचन बहुवचनान्येकसः एकवचन बहुवचन सुपः लब्धप्रथमादिसंज्ञा लब्धप्रथमादिसंज्ञाः या सन्ति तत्र क्रमेण एकवचन द्विवचन बहुवचनसंज्ञाः भवन्ति इति सूत्रस्य सुप इति सूत्रस्य अर्थः तर्हि सु इत्यस्य एकवचन औ जस् इति क्रमेण एकवचन द्विवचन बहुवचन संज्ञा विधीयते एवमेव द्वितीयायां तृतीयायां सर्वत्र विभक्तौ एवमेव अवगन्तव्यम् उत्तम तिङस्त्रीणि त्रीणि इति सूत्रात् त्रीणि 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 इति पदं तान्येकवचन इत्यादि सूत्रं च सम्पूर्णम् अनुवर्तते इति तिङस्त्रीणि त्रीणि इत्यतः त्रीणि त्रीणि इति अनुवर्तते तथा च तान्येकवचन द्विवचन बहुवचन इति अनुवाद सम्पूर्णं सूत्रं
अनुवर्तते तदानीं सूत्रस्य अर्थो भवति सुपात्रीणि त्रीणि वचनानि क्रमेण क्रमशः एकैकम् मने एकसः अर्थात् एकैकस्य एकवचन द्विवचन बहुवचन संज्ञा स्युः भवन्ति इत्यर्थः। एकशः इति एकैकम् इत्यर्थः। तान्नेकवचन द्विवचन बहुवचनान्नेकसः अत्र अस्मिन् सूत्रे एकसः इति पदं दत्तमस्ति। तर्हि एकसः इति तावत् प्रतीकमादाय इदानीं मनोरमायां दीक्षितेन लिख्यते कि एकसः इति कथं लिखितम् अस्ति। संख्येकवचनाच्च इति वीप्सायां प्रथमान्तात् छस् एकसः इत्यस्य एकैकम् इत्यर्थः। एकसः इत्यस्य अर्थः एकैकम् इत्यर्थः। एकसः इत्यत्र किं भवति, एकशब्दः संख्यावाची वर्तते। एकशब्दः संख्यावाची संख्यावाची एकशब्दात् एकं सूत्रमस्ति संख्यैकवचनात्। संख्यावाची शब्दात् अच्छा एकवचनात् अर्थात् परिमाणवाची एकवचनेन परिमाणवाचकः शब्दः गृह्यन्ते। तर्हि संख्यावाची शब्दात् परिमाणवाचक शब्दात् च षस् प्रत्ययो भवति दीप्सायां। दीप्सायां षस् प्रत्ययो भवति षस् प्रत्ययो भवति। तर्हि अत्र संख्यावाची अस्ति एक शब्दः अथवा परिमाणवाची अस्ति संख्यावाची अस्ति। एकत्व संख्यावाची एक शब्दः संख्यैकवचनाच्च सूत्रेण दीप्सायां षस् प्रत्ययः षस् प्रत्यये कृते सति एकसः इति पदं सिद्धं भवति। उत्तम। एकसः इति पदं तावत् षस् प्रत्यये कृते सति साधु भवति। दीप्सा इत्यस्य कर्ता व्याप्तुम् इच्छा दीप्सा यथा मैंने कृत्सेन कृत्सेन बोधयितुं साकल्येन बोधयितुं इच्छा दीप्सा व्याप्तुम् इच्छा दीप्सा अर्थात् साकल्येन बोधयितुम् इच्छा दीप्सा साकल तथा वृक्षं वृक्षं प्रतिवा प्रतिपरि अनुवा सिञ्चति। अत्र एकमपि वृक्षं त्यक्तुं न शक्नोति अर्थात् साकल्येन वृक्षं वृक्षस्य सेकं कर्तुम् इच्छति इति तात्पर्यमस्ति। साकल्यं तावत् विवक्षितं विद्यते अतः तापि साकल्यम् एव दीप्सा दीप्सा पदस्य अर्थः। अतः व्याप्तुम् इच्छा दीप्सा इति तावत् अत्र अर्थः वर्तते। तस्मिन् अर्थे तावत् षस् प्रत्ययो हेतो विद्यते। बुद्धं स्पष्टमस्ति पङ्क्ते हार्दभाव बुद्ध अग्रे यत्तु प्राचा एकैकस इति उक्तं तत् अयुक्तम्। यत्तु प्राचा एकैकस इति उक्तं तत् अयुक्तं। ससैव विप्सायाम् उक्तत्वेन द्विवचना अयोगात् येन इदानीम् उच्यते प्राचीनैः उच्यते कि भाई अयि भो तान्नेकवचन द्विवचन बहुवचनान्नेकस इत्यत्र एकैकस इत्यर्थः। एकैकम् इत्यर्थः न दीक्षितेन एकैकम् अर्थः लिखितः प्रत्येकम् इत्यर्थः लिखितः किन्तु प्राचीनवैयाकरणैः किं लिखितम् एकैकसः एकैकसः एकसः इत्यस्य एकैकसः। तर्हि एकैकसः इत्यस्य खण्डनं कर्तुं प्रौढमनोर्माकारः दीक्षितः ब्रूते यत् एकैकसः इति प्राचा यदुक्तं तद् अयुक्तम् अस्ति तत् साधु नास्ति। एकैकसः इति यो हि प्रयोगः प्राचा कृतः स प्रयोगः साधु नास्ति। एकैकसः इति असाधु एव विद्यते अतः एकसः इत्येव साधु। एकैकसः इति तावत् असाधु प्रयोगः कथम् असाधु प्रयोगः तदानीं हेतुः ददाति भक्तो जिदीक्षितः हेतुं ददाति। किं हेतुः दीयते श्रीमता भक्तो जिदीक्षितेन हेतुं ददाति यत् अत्र तावत् दीप्सायां षस् प्रत्ययः। तर्हि दीप्सायां षस् प्रत्ययः अत्र तर्हि एकैकसः इत्यत्र एकशब्दात् यदि षस् प्रत्ययः क्रियते तदानीं किं द्युत्वं भवितुम् अर्हति। किम् एकः नियमः अस्ति उक्तार्थानाम् अप्रयोगः। उक्तार्थानाम् अप्रयोगः अर्थात्
कश्चन व्यास अस्ति अथवा कश्चन अध्यापक अस्ति अत्र प्रातः काले आचार्य श्रीधर मिश्र महोदय अत्र आगत्य सरूपाणाम एक शेष एक व्यक्तौ इति सूत्रम अध्यापितवान् श्रीधर अध्यापितवन्तः आचार्य श्रीधर मिश्र महोदय आचार्य श्रीधर मिश्र महोदय न सरूपाणाम एक शेष एक व्यक्तौ इति सूत्रम अध्यापितम् तदानीम् अहमपि आगत्य मया इति उच्यते अयि भो छात्राः इदानीम् अहं सरूपाणाम् एक शेष एक व्यक्तौ इति सूत्रम् आदाय पाठयामि तदानीं किं भविष्यति भवतां समेषाम् अरुचि चरे प्रातःकाले तदेव इदानीमपि तदेव अयि भो कथम् अत्र आगतः तर्हि अस्मात् कारणात् उक्तार्थानाम् अप्रयोगः उक्तस्य अर्थस्य अप्रयोगः अतएव अस्माभिः किं क्रियते अतएव अस्माभिः यः पाठः त्यक्तः अस्ति यः पाठः इदानीम् अवशिष्टः विद्यते सः इदानीं पाठ्यते स्वरूपाणाम् एक शेष एक व्यक्तौ अथवा अर्थवधातुप्रत्ययः धात्वधिकं यत् पाठितमस्ति तन्न पाठ्यते यतो हि उक्तार्थानाम् अप्रयोगः यदि उक्तस्य अर्थस्य प्रयोगः न कर्तव्यः यदि प्रयोगः लोके दृश्यते उक्तार्थानाम् अप्रयोगः तद्वत् तत्रापि शस् प्रत्ययेन तावत् विप्सा उक्ता वर्तते सच् प्रत्ययेन यदि विप्सा उक्ता अस्ति व्याप्तुम् इच्छा अस्ति एकैकम् इत्यर्थः षष् प्रत्ययेन यदि आगच्छति तद्वित् प्रत्ययेन आगच्छति तर्हि पुनः तावत् एकशब्दस्य द्वित्वम् असाधु एव विद्यते अतः द्वित्वं न कर्तव्यम् एकशब्दस्य द्वित्वं विधाय प्राचीनैः एकैकसः इति यो हि प्रयोगः कृतः सः प्रयोगः असाधु एव विद्यते उक्तार्थानाम् अप्रयोगः इति न्यायात् अर्थात् विप्सया एव तद्वित् प्रत्ययेनैव तावत् विप्सा उक्ता अस्ति द्विर्वचनेन यो हि अर्थः आगच्छति स अर्थः सश प्रत्ययेनैव तावत् जातः अतः पुनर्द्वित्वम् असाधु एव विद्यते अतः द्वित्वं विधाय प्राचा एकैकसः इति यो हि प्रयोगः कृतः स प्रयोगः असाधु एव विद्यते इति भट्टोजिदीक्षितेन प्रतिपाद्यते अतः एकैकसः इति प्राचा यत् उक्तं तत् अयुक्तं शुद्धं हेतु दत्तः ससैव विप्सा उक्ता सत् प्रत्ययेनैव विप्सा उक्ता विद्यते अतः प्रकृते द्वित्वं तावत् असाधु एव विद्यते उक्तार्थानाम् अप्रयोगः इति न्यायेन प्रकृते तावत् द्वित्वं न कर्तव्यं तद्वित् प्रत्ययेनैव तावत् द्वित्वेन यः अर्थः आगच्छति स अर्थः स्वतः एव तद्वित् प्रत्ययेन उक्ता विद्यते प्रत्ययेन उक्ता विद्यते तर्हि पुनस्तावत् द्वित्वं न कर्तव्यम् अतः प्राचां मतम् अयुक्तमेव विद्यते हा बुद्धं सर्वैः अग्रे चलामः हा अग्रे ससैव विप्साया युक्तत्वेन द्विर्वचन अयोगात् ससैव विप्सा उक्ता अर्थात् तद्वित् जो हि सस् प्रत्ययः तेनैव विप्सा उक्ता विद्यते अतः तावत् द्विर्वचनायोगात् द्विर्वचनं प्रकृते यदि क्रियते तर्हि द्विर्वचनस्य द्वित्वं भवितुं नार्हति उक्तार्थानाम् अप्रयोगात् इति नियमः इति नियमः वर्तते कश्चन नियमः विद्यते नियमस्य स्वरूपं मया प्रसङ्गं प्रतिपादितमेव तावत् एव तावत् न कर्तव्यः येन न अप्राप्तिन्यायेन द्विवचन अपवादः सस् इति सिद्धान्तः किं किं येन न अप्राप्तिन्यायेन द्विवचन अपवादः सस् इति सिद्धान्तः यत्तु आहुः किमुक्तम् उच्यते कि द्वित्वम् असाधु द्विवचनम् असाधु तर्हि उच्यते कि अयि भो द्वित्वम् असाधु कथम् अथ तावत् ससैव मास्तु द्वित्वं स्यात् तदानीम् उच्यते कि अयि भो तावत् एकः न्यायः अस्ति शस् प्रत्ययः अपवादः द्वित्वं तावत् सामान्यं सामान्यशास्त्रं द्वित्वविधायकं यत् शास्त्रं तत् सामान्यमस्ति उत्तमं तर्हि द्वित्वं प्रवाद्य सस् प्रत्ययो प्रवर्तते सस् प्रत्ययः अपवादः द्वित्वस्य अपवादः तदानीम् उच्यते कथं द्वित्वस्य अपवादः तदानीम् एकः न्यायः दत्तः अपवादस्वरूपं बोधयितुम् एकस्ता एका परिभाषा आगता एकं वचनम् आगतम् एकः नियमः आगतः स च नियमः कः तर्हि स च तं नियमं वदति श्रीमान् भट्टोजिदीक्षितः स च नियमः अस्ति येन न प्राप्ते
योपधि आरभते सतस्य बाधको भवति। अयम भावः अस्य परिभाषायाः अस्य नियमस्य कः अर्थः। भवत् सुकश्चन जानाति भवान्, भवान् पदे तर्हि अहम् अग्रे तावत् वक्ष्यामि। येन न अप्राप्ति न्याय नाम नै द्वयम् अस्ति, नै द्वयम् इत्युक्ते अवश्य प्राप्तिः इति अर्थः आयाति। अतः येन अवश्य प्राप्तौ योगिभिः आरभ्यते स तस्य अपवादो भवति, इत्युक्ते यः उत्सर्गः वर्तते तेन अवश्य प्राप्तौ, तदा पुनः यः विधिः आरभ्यते स तस्य अपवादो भवति इत्यर्थः। स तस्य अपवादो भवति, उत्सर्गस्य अपवादः भवति। एवमस्ति येन न प्राप्ते योपधि आरभ्यते स इदम् अपवादस्वरूपम्। किं कः को कः अपवादः? येन न प्राप्ते योपधि आरभ्यते सः अपवादः इति अपवादस्य स्वरूपमस्ति। किमस्ति अपवादस्य स्वरूपं? किं येन न प्राप्ते योपधि आरभ्यते सः अपवादः। बुद्धम् अपवादस्य स्वरूपम् इदमस्ति, सपर्यन्तम् अपवादस्य स्वरूपम्। यथा अनेन उक्तं कि अत्र तावत् न प्राप्ति अप्राप्ति और न अप्राप्ति न प्राप्ति, न प्राप्ति अप्राप्ति और न अप्राप्ति न प्राप्ति, तस्मिन् न प्राप्तौ न प्राप्तौ। तर्हि अत्र तावत् न द्वयं द्वयस्य उपादानं कृतमस्ति। अत्र न द्वयस्य उपादानं किमर्थं? तदानीम् उच्यते न द्वयोपादानं प्रकृते दाढबोधनाय, प्रकृते दृढता दृढताया बोधो यथा स्यात् तदर्थं न द्वयोपादानं क्रियते। न द्वयस्य उपादानं तत्र भवति यदा प्रकृते दृढता दृढताया बोधनं कारयितुं वक्ता इच्छति, तदानीं न द्वयस्य उपादानं भवति। अत्र तावत् न प्राप्ति अप्राप्ति, न अप्राप्ति न प्राप्ति, तर्हि प्राप्ति इत्येव स्यात् अर्थात् अभावाभाव भावस्वरूप एकः नियमः अस्ति। अर्थात् घटः अस्ति अत्र घटः अस्ति अथवा अत्र घटः नास्ति, अत्र घटः नास्ति इति नास्ति, अत्र घटः नास्ति इति नास्ति, अत्र घटः अस्ति अत्र घटः नास्ति इति नास्ति, उभयोर्मध्ये भेदः अस्ति। कः भेदः? अवश्य घट अत्र अवश्यं घटः अस्ति, केनचित् उक्तं कोणे घटः अस्ति, तेन अत्र आगत्य तावत् दृष्टवान् तत्र तस्मिन् प्रकोष्ठे तत्र घटः नास्ति, तत्र घटः नास्ति। तदानीं गुरुणा उक्तम् अयि भो तत्र घटः नास्ति इति नास्ति, तत्र घटः अवश्यमस्ति। अरे कोणः न तिष्ठ तया कोणः न तिष्ठ, अत्र घटः नास्ति इति नास्ति, पश्यतु तदानीम् अवश्यं घटः अस्ति। तर्हि यत्र द्वयस्य उपादानं विधीयते तर्हि तत्र दृढता अवश्य इत्यर्थस्य प्रतीतिर्भवति। तद्वत् अत्रापि अवश्य इत्यर्थस्य प्रतीतिः अर्थात् यत् कर्तिक अवश्येन इत्यत्र कर्तन तृतीया व्यक्ति, यत् कर्तिक अवश्यं प्राप्तौ यः आरभ्यते स अपवादः। इदानीम् एकत्र सरले उदाहरणे भवन्तः पश्यन्तु, एकं सूत्रमस्ति आद्गुणः, अपरं च सूत्रमस्ति वृद्धिरेचि। वृद्धिरेचि सूत्रम् अपवादभूतं सूत्रम् और उत्सर्गसूत्रम् आद्गुणः इति सूत्रम्। आद्गुणः इति इत्यस्य उद्देश्यं किम्? आद्गुणः इति कदा प्रवर्तते? अवर्णधन अचित्वस्थ इत्यस्याम् अवस्थायाम्। आद्गुणः इति सूत्रं कदा प्रवर्तते? अवर्णधन अच इत्यस्याम् अवस्थायाम् न। वृद्धिरेचित् सूत्रं कदा प्रवर्तते? अवर्णधन एच इत्यस्याम् अवस्थायाम्, अवर्णधन एच इत्यस्याम् अवस्थायां वृद्धिरेचित् सूत्रं प्रवर्तते। अवर्णधन अच इत्यस्य अन्तः कुक्षौ अवर्णधन एच अस्ति न वा? अस्ति। यत्र जस्मिन् उदाहरणे अवर्णधन एच अस्ति तत्र आद्गुणः इत्यस्य प्राप्ति भविष्यति न वा? अवर्णधन अच भविष्यति न वा? अवर्णधन अच भविष्यति, अवर्णधन अच भविष्यति तर्हि आद्गुणः इत्यस्य प्राप्ति।
प्रतिरेज इति सूत्रस्य आगुणः इति सूत्रातिरिक्ते स्थले प्रवृत्तिः नास्ति अर्थात् आगुणः इति सूत्रस्य अवश्य प्राप्तौ वृद्धिरेज इति सूत्रम् आरभ्यते अतः अयम् अपवादः इदम् अपवादसूत्रम् येन न प्राप्तौ आगुणः इत्यस्य अवश्य प्राप्तौ वृद्धिरेज इति आरभ्यते अतः वृद्धिरेज इति अपवादः बुद्धं स अपवादः अर्थात् स अपवादः तस्य बाधकं भवति अतः निरवकाशः स्यात् निरवकाशत्वेन स अपवादः अर्थात् वृद्धिरेज इति अपवादः तस्य अर्थात् आद्गुणः इति उत्सर्गशास्त्रस्य बाधको भवति अतः गुणापवादः अत एव तावत् कौमुद्यां विलिख्यते गुणापवादः येन न प्राप्ते यो विधि आरभ्यते स अपवाद तथा वृद्धिरेचि इति सूत्रम् अपवाद जेन जेन न प्राप्ति न्याया तद्वत् अत्रापि तद्वत् अत्रापि प्रकृतस्थले द्विवचन द्विवचनस्य अवश्य प्राप्तौ द्विवचनस्य अवश्य प्राप्तौ तावत् सस् प्रत्ययः आरभ्यते दीप्सायां सस् प्रत्ययः सस् प्रत्ययः दीप्सायां सस् प्रत्ययः तर्हि द्विवचनस्य अवश्य प्राप्तौ यत्र यत्र तावत् द्विवचनस्य प्राप्ति तत्र तत्र दीप्सा भवत्येव तत्र दीप्सा चेत् तर्हि द्विवचनस्य अवश्य प्राप्तौ सस् प्रत्ययः आरभ्यते स सङ्ख्यैकवचनात् इत्यनेन सस् अपवादः स अपवादः सस् द्विवचनस्य द्विवचनस्य बाधको भवति अतः येन न प्राप्ति न्यायेन द्विवचनस्य अपवादः सस् प्रत्ययः अत एव तावत् इदं सर्वम् अभिप्रेत्य उक्तं कि द्विवचनस्य अपवादः सस् प्रत्ययः बुद्धमेतत् काचित् शङ्का नास्ति अग्रे चलामः चलतु यत्वाहुः सर्वे द्वे इत्यत्र एकै सर्वस्य द्वे इत्यत्र एकैकसो ददातीति भाष्यप्रयोगात् तान्येक इति सूत्रे एकस इति सूत्रकारनिर्देशात् चोवयं साध्यति तन्न उदाहृतं भाष्यस्यान्यविषयत्वात् इदानीं पुनः शङ्क्यते कि वहा किमस्ति सूत्रकारेण तान्येक वचन द्विवचन बहुवचनान्येकस इति एकस इति इत्यस्य प्रयोगः कृतः अस्ति तर्हि भगवतः पाणिनेः प्रामाण्यात् एकस इति पदं साधु अस्माकं ऋषिप्रामाण्यात् अस्माकं मते त्रयः आचार्याः प्रमाणभूताः सन्ति तर्हि पाणिनि भगवतः तत्रापि यत् अस्ति रहस्यं कदाचित् पश्चात् पश्यामः कथं प्रामाण्यं पाणिनेः कथं कात्यायनस्य प्रामाण्यं कथं पतञ्जले अत्रापि रहस्यं किञ्चिदस्ति तर्हि अत्र अस्माकं मते त्रयः आचार्याः प्रमाणभूताः सन्ति तर्हि अत्र भगवतः पाणिनेः प्रामाण्या एकसः इति पदं साधु तथा च सर्वस्य द्वे इति सूत्रे तावत् महाभाष्यकारेण एकः प्रयोगः कृतः एकैकसो ददाति कः प्रयोगः कृतः एकैकसो ददाति तर्हि एकैकसो ददाति इति महाभाष्यकारस्य प्रयोगः महाभाष्य तर्हि महाभाष्य इदानीं दीक्षितः पूर्वपक्षं करोति एकैकसः प्राचीनैः किं कृतं प्राचीनैः एकैकसः एकसः इत्यस्य एकैकसः इत्यर्थः कृतः तदानीं दीक्षितेन उक्तम् एकैकसः इति न साधु नास्ति तदानीं तत्पक्षतः पूर्वपक्षी यः वर्तते पूर्वपक्षी प्राचीनः अस्ति प्राचीनपक्षम् आदाय इदानीं पूर्वपक्षिणः पक्षम् आदाय भट्टोजि दीक्षितः स्वयम् एव पूर्वपक्षं दृढीकरोति दृढयति पूर्वपक्षं दृढयति श्रीमान् भट्टोजि दीक्षितः किं वदति कि भगवता पाणिनिना तान्येकवचन द्विवचन बहुवचनान्येकसः इति एकसः इति प्रयोगः कृतः अस्ति अतः भगवतः पाणिनेः प्रामाण्या एकसः इति प्रयोगः अपि साधु तथा च महाभाष्यकारेण सर्वस्य द्वे सूत्रे एकैकसः ददाति इति प्रयोगः कृतः
एकैकसः इति प्रयोगोऽपि साधु अतः उभयमपि साधु एकसः इत्यपि साधु एकैकसः इत्यपि साधु अतः यद् इदानीम् उक्तं सस इति अपवादः अतः ससैव विप्सा उक्ता एकैकसः इति असाधु इति यद् पूर्वं मया उक्तं तत् तावत् असाधु प्रतीयते इति यदि पूर्वपक्षी वदति चेत् तथा पूर्वपक्षी वक्तुं न शक्नोति कथं तं न सम्यक् इति दीक्षितः स्वयमेव पूर्वपक्षमुपस्थाप्य तस्य खण्डनं करोति अर्थात् भाष्य प्रामाण्या एकैकसः इत्यपि साधु भगवतः पाणिनेः प्रामाण्या एकसः इत्यपि साधु इति यदि पूर्वपक्षी वदति तर्हि तं न अर्थात् तं न सम्यक् अर्थात् एवं वक्तुं न शक्यते कथमिति चेत् तदानीं भट्टोजी दीक्षितः अस्य पूर्वपक्षस्य उत्तरं ददाति कि अयि वो पूर्वपक्षी भवद्भिः यद् उच्यते उभयं साधु एवम् एकैकसः इति यो हि प्रयोगः मया कृतः स प्रयोगः अपि साधु तदानीम् उच्यते एवं नास्ति यतो हि भाष्यकारस्य यो हि एकैकसो ददाति इति प्रयोगः स प्रयोगः अन्यप्रयोगविषयत्वात् अर्थात् स तावत् विप्सार्थे सप्रत्यय सस् प्रत्यय कृते सति एकैकसः प्रयोगः भाष्यकारेण कृतः अस्ति इति एवं नास्ति भाष्यकारेण एकैकसो ददाति तत्र एकैकसः इति यो हि प्रयोगः कृतः स प्रयोगः तावत् सङ्ख्यैकवचनाच्च इति सूत्रेण सस् प्रत्यय कृते सति नास्ति तस्य अन्यविषयत्वात् अर्थात् अन्येन सूत्रेण स प्रत्ययो विहितः अस्ति केन अन्येन सूत्रेण सस् प्रत्ययो विहितो अस्ति तर्हि सस् प्रत्ययः भवाल्पार्थात् छकारकादन्तरस्याम् इति एकं सूत्रमस्ति तेन सूत्रेण तावत् तेन सूत्रेण सस् प्रत्ययो विहितः अस्ति केन सूत्रेण एकैक भाष्यकारस्य यो हि एकैकसः प्रयोगः तत्र केन सूत्रेण सस् प्रत्ययः विहितः अस्ति स च सस् प्रत्ययः विप्सायां न भवति सङ्ख्यैकवचनाच्च सूत्रेण सस् प्रत्ययः विप्सायां भवति अतः अत्र सङ्ख्यैकवचनात् सूत्रेण विप्सायां वर्तते तथा च भवाल्पार्थात् छकारकादन्तरस्याम् इति सूत्रेण यो हि सस् प्रत्ययः भवति स च सस् प्रत्ययः कस्मात् भवति बहवर्थकात् प्रातिपदिका अल्पार्थात् प्रातिपदिका तर्हि एकशब्दस्य अत्र तावत् संख्यारूपः अर्थः नास्ति एकशब्दस्य अनेके अर्थाः सन्ति एकशब्दस्य के अर्थाः सन्ति तदानीम् उच्यते एकशब्दस्य तावत् अनेके अर्थाः सन्ति के अर्थाः सन्ति तदानीम् एकशब्दस्य लिखतु श्लोकं यदि जानात् तर्हि मा लिखतु न जानात् चेत् लिखतु एकोऽन्यार्थे प्रधाने च एकोऽन्यार्थे प्रधाने च प्रथमे केवले तथा एकोऽन्यार्थे प्रधाने च प्रथमे केवले तथा साधारणे समानिल्पे संख्यायां च प्रयुज्यते इति अर्थः सन्ति कर्तः एकोऽन्यार्थे प्रधाने च प्रथमे केवले तथा एकोऽन्यार्थे प्रधाने च प्रथमे केवले तथा साधारणे समानेल्पे समाने अल्पे साधारणे समानेल्पे संख्यायां च प्रयुज्यते अर्थात् एकशब्दस्य अन्य अर्थ एकोऽन्यार्थे प्रधाने अर्थे एक शब्दस्य प्रयोगः एकोऽन्यार्थे प्रधाने च प्रथमे अर्थे अपि एक शब्दस्य प्रयोगः एकोऽन्यार्थे प्रधाने च प्रथमे केवले अर्थे असहाय अपि एक शब्दस्य प्रयोगः केवले अर्थे केवले तथा साधारणे अर्थे सामान्य अर्थे अपि एक शब्दस्य प्रयोगः साधारणे समान शब्दः अपि अर्थः समान रूपः अपि अर्थः एक शब्दस्य
समानेर्थे संख्यायां च समा साधारणे समानेर्थे समाने अल्पे अल्पे अर्थे अल्प अर्थ साधारणे समानेर्थे संख्यायां च प्रयुज्यते अथ च एक शब्दस्य एकत्व संख्या रूप अर्थोपि विद्यते एते अनेकी अर्था एक शब्दस्य सन्ति तर्हि एक शब्दस्य अन्यः कश्चन अन्यः एव कश्चन अर्थः वर्तते अत्र तावत् संख्या रूप अर्थः नास्ति अत्र तावत् एक शब्द अल्पार्थको विद्यते अतः अल्पार्थकायो हि एक शब्दः तेन एक शब्देन तस्मात् एक शब्दात् बहव अल्पार्थात् सस्कारकात् अन्यतरस्याम् इति सूत्रेण सस प्रत्येकते प्रकृते द्युत्पेक्षते सति एकैकसः ददाति इति भाष्यकारेण प्रयोगः कृतः तत्र भिप्सायां सस प्रत्ययो नास्ति इति कृत्वा प्रकृते अपि द्युत्वं विधीयते तत्र प्रकृते द्युत्वं भवितुमर्हति एकैकसो ददाति इति भाष्यप्रयोगे द्युत्वं भवितुमर्हति यतोहि सस प्रत्ययस्य भिप्सारूपः अर्थः नास्ति किन्तु तान्येकवचन द्विवचन बहुवचनान्येकसः इत्यत्र एकसहित्यत्र सैख्यैकवचनाच्चित्रेण सस प्रत्ययः भिप्सायामर्थे वर्तते अतः अत्र तावत् द्युत्वं प्रकृते द्युत्वं भवितुं नार्हति ससैव तावत् भिप्सा उक्ता विद्यते अतः प्रकृते द्युत्वं भवितुं न शक्यते दुर्वचनापवादः सस प्रत्ययः कः सस प्रत्ययः सङ्ख्यैकवचनाच्चित्रेण वीतः सस प्रत्ययः बहवाल्पार्था सस्कारकादन्यतरस्याम् इति सूत्रेण सस प्रत्ययः अपवादः नास्ति इति भावः इति भावमादाय दीक्षितेन उत्तरितं यत् भाष्यप्रामाण्य एकैकसः प्रयोग इत्यपि साधु एकस सूत्रप्रामाण्यात् एकसः इति प्रयोगोऽपि साधु एवं वक्तुं न शक्यते इति दीक्षितेन भगवता श्रीमता भट्टोजि दीक्षितः इदं समाधानं दत्तम् इदानीं तावत् आचार्याः श्री धर्मेश्वर महोदयाः समागताः सन्ति अतः अत्र अयं पाठः अत्रैव परिसमाप्यते यदि अत्र तावत् केषाञ्चन प्रश्नाः स्युः तर्हि प्रश्नाः भवितुमर्हन्ति इदानीं प्रश्नाः भवितुमर्हन्ति प्रश्नं पृच्छन्तु इदानीम् आचार्याः समागताः सन्ति अतः तावत् ते पाठयिष्यन्ति यदा ते अन्य आचार्या न तदानीम् अहम् आचार्य यदा अन्य आचार्या तदानीं ते एव आचार्या बहिष्टात् समागता अतः तेषामेव श्रवणम् अस्माभिः कृतं यदा ते आगच्छन्ति ते पाठयिष्यन्ति ते यदा अन्ये न तदानीम् अहम् अस्तु अद्य प्रश्नः अस्ति कश्चित् नास्ति शङ्कावकाशः नास्ति अस्तु धन्यवादः एक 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 एक